श्रीगणेशाय नमः ॐ नमस्ते श्रीकुलदेवी कुलेश्वरी कुलसंरक्षणी माता कौलिकी ज्ञानप्रकाशिनी वन्दे श्रीकुलपूजा कूलाम्बाकुलरक्षिणी वेदमाता जगत्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्ध्या महाघोरा त्राहिमां शरणाङ्गतं त्रैलोक्यहृदयं शोभे देवीपं परमेश्वरी भक्तानुग्रह ेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानाहितकारिणि कुलवृद्धिकरी माता त्राहिमां शरणाङ्गतम् चिदक्रीमण्डलं सम्भूता राज्यं वैभवकारिणी प्रकटिता सुरेशानि वन्दे त्वां राजगौरवम् त्वदीये कुले जातः त्वामेव शरणं गता त्वतः आदे त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम्